अथ 35 सर्गः। तेन शङ्खविमिश्रेण भेरी शब्देन नादिना उपयाति महाबाहो रामः परपुरञ्जयः। तम् निनादम् निशम्याथ रावणो राक्षसेश्वरः। मुहूर्तम् ध्यानमास्थाय सचिवानभ्युदैक्षत। अथ तान् सचिवांस्तत्र सर्वानाभाष्य रावणः। सभाम् सन्नादयन् सर्वामित्युवाच महाबलः। जगन्सन्तापनः क्रूरो गर्हयन् राक्षसेश्वरः। तरणम् सागरस्यास्य विक्रमम् बलपौरुषम् यदुक्तवन्तो रामस्य भवन्तस्तन्मया श्रुतम्। भवतश्चाप्यहम् वेद्मि युद्धे सत्यपराक्रमान्। तूष्णीकानीक्षतोऽन्योन्यम् विदित्वा रामविक्रमम्। ततस्तु सुमहाप्राज्ञो माल्यवान्नाम राक्षसः रावणस्य वचः श्रुत्वा इति मातामहोऽब्रवीत्। विद्यास्वभिविनीतो यो राजा राजन्नयानुगः। स शास्ति चिरमैश्वर्यमरींश्च कुरुते वशे। सन्दधानो हि कालेन विगृह्णंश्चारिभिः सह। स्वपक्षे वर्धनम् कुर्वन् महदैश्वर्यमश्नुते। हीयमानेन कर्तव्यो राज्ञा सन्धिः समेन च। न शत्रुमवमन्येत ज्यायान् कुर्वीत विग्रहम्। तन्मह्यम् रोचते सन्धिः सह रामेण रावण। यदर्थमभियुक्तोऽसि सीता तस्मै प्रदीयताम्। तस्य देवर्षयः सर्वे गन्धर्वाश्च जयैषिणः। विरोधम् मागमस्तेन सन्धिस्ते तेन रोचताम्। असृजद्भगवान् पक्षौ द्वावेव हि पितामहः। सुराणामसुराणाम् च धर्माधर्मौ तदाश्रयौ। धर्मो हि श्रूयते पक्ष अमराणाम् महात्मनाम्। अधर्मो रक्षसाम् पक्षो ह्यसुराणाम् च राक्षस। धर्मो वै ग्रसते धर्मम् यदा कृतमभूद्युगम्। अधर्मो ग्रसते धर्मम् यदा तिष्यः प्रवर्तते। तत्त्वयाचरता लोकान् धर्मोऽपि निहतो महान्। अधर्मः प्रगृहीतश्च तेनास्मद्बलिनः परे। सप्रमादात् प्रवृद्धस्ते धर्मो हिर्ग्रसते हिनः। विवर्धयति पक्षम् च सुराणाम् सुरभावनः। विषयेषु प्रसक्तेन यत्किञ्चित्कारिणा त्वया। ऋषीणामग्निकल्पानामुद्वेगो जनितो महान्। तेषाम् प्रभावो दुर्धर्षः प्रदीप्त इव पावकः। तपसा भावितात्मानो धर्मस्यानुग्रहे रताः। मुख्यैर्यज्ञैर्यजन्त्येते तैस्तैर्यत्ते द्विजातयः। जुह्वत्यग्नींश्च विधिवद्वेदांश्चोच्चैरधीयते। अभिभूय च रक्षांसि ब्रह्मघोषानुदीरयन्। दिशो विप्रद्रुताः सर्वास्तनयित्नुरिवोष्णगे। ऋषीणामग्निकल्पानामग्निहोत्र समुत्थितः। आदत्ते रक्षसाम् तेजो धूमो व्याप्य दिशो दश। तेषु तेषु च देशेषु पुण्येष्वेव दृढव्रतैः। चर्यमाणम् तपस्तीव्रम् सन्तापयति राक्षसान्। देवदानवयक्षेभ्यो गृहीतश्च वरस्त्वया। मनुष्या वानरा रक्षा गोलाङ्गूला महाबलाः। बलवन्त इहागम्य गर्जन्ति दृढविक्रमाः। उत्पातान् विविधान् दृष्ट्वा घोरान् बहुविधान् बहून्। विनाशमनुपश्यामि सर्वेषाम् रक्षसामहम्। खराभिस्तनिता घोरा मेघाः प्रतिभयङ्कराः। शोणितेनाभिवर्षन्ति लङ्कामुष्णेन सर्वतः। रुदताम् वाहनानाम् च प्रपतन्त्यश्रुबिन्दवः। रजोध्वस्ता विवर्णाश्च न प्रभान्ति यथा पुरम्। व्यालागोमायवो गृध्रा वाष्यन्ति च सुभैरवम्। प्रविश्य लङ्कामारामे समवायांश्च कुर्वते। कालिकाः पाण्डुरैर्दन्तैः प्रहसन्त्यग्रतस्थिताः। स्त्रियः स्वप्नेषु मुष्णन्त्यो गृहाणि प्रतिभाष्य च। गृहाणाम् बलिकर्माणि श्वानः पर्युपभुञ्जते। खराघोषु प्रजायन्ते मूषकानकुलेषु च।
मार्जाराद्वीपिभिः सार्धम् सूकराः शुनकैः सह किन्नरा राक्षसैश्चापि समेयुर्मानुषैः सह पाण्डुरा रक्तपादाश्च विहगाः कालचोदिताः राक्षसानाम् विनाशाय कपोता विचरन्ति च चीचीकूचीति वाशन्त्यः शारिकावेश्मसु स्थिताः पतन्ति ग्रथिताश्चापि निर्जिताः कलहैषिभिः पक्षिणश्च मृगाः सर्वे प्रत्यादित्यम् रुदन्ति ते करालो विकटो मुण्डः पुरुषः कृष्णपिङ्गलः कालो गृहाणि सर्वेषाम् काले कालेऽन्ववेक्षते एतान्यन्यानि दुष्टानि निमित्तान्युत्पतन्ति च विष्णुम् मन्यामहे रामम् मानुषम् रूपमास्थितम् न हि मानुषमात्रोऽसौ राघवो दृढविक्रमः येन बद्धः समुद्रे च सेतुः स परमाद्भुतः कुरुष्व नरराजेन सन्धिम् रामेण रावणा ज्ञात्वावधार्य कर्माणि क्रियतामायति क्षमम् इदम् वचस्तस्य निगद्यमाल्यवान् परीक्ष्य रक्षोऽधिपतेर्मनः पुनः अनुत्तमेषूत्तमपौरुषो बली बभूव तूष्णीम् समवेक्ष्य रावणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 35 सर्गः।